नमः। सदाचारः इति पाठः अस्माभिः पठ्यमानः वर्तते। श्लोकाः सर्वेपि प्रायः कण्ठे सन्ति इति चिन्तयामि। सन्ति ननु छात्राः? तत्र अभ्यासभागे रेखाङ्कितपदानि आधृत्य प्रश्ननिर्माणं कुरुत। एषः भागः अस्माभिः यद्यपि कृतः तथापि केचन विषयान् वयं पश्यामः। यथा प्रश्नवाचकाः शब्दाः के भवन्ति? तत्र किं, कथं, कुत्र, कति, कदा, कुतः, किमर्थम् एते 7 प्रश्नवाचकाः ककाराः, अर्थात् ककारः आदौ वर्तते। येषां शब्दानां ते ककारादयः। एवं 7 शब्दाः ककारादयः प्रश्नवाचकाः। तत्र प्रथमः शब्दः किम् इति। एतस्य 3 लिङ्गेष्वपि रूपाणि भवन्ति। तेषां शब्दानां क्रमेण 7 विभक्तिषु रूपाणि भवन्ति। रूपाणि एकवारं पश्यामः। सुलभानि भवन्ति, कण्ठे धर्तुं धरामः। किं शब्दस्य पुल्लिङ्गरूपाणि? कः कौके, कं कौकान्, केन काभ्यां कैः, कस्मै काभ्यां केभ्यः, कस्मात् काभ्यां केभ्यः, कस्य कयोः केषां, कस्मिन् कयोः केषु। तस्यैव किम् इति शब्दस्य स्त्रीलिङ्गरूपाणि। का के काः, कां के काः, कया काभ्यां काभिः, कस्यै काभ्यां काभ्यः, कस्याः काभ्यां काभ्यः, कस्याः कयोः कासां, कस्यां कयोः कासु। किं शब्दस्य नपुंसकलिङ्गरूपाणि। किं के कानि, किं के कानि, केन काभ्यां कैः, कस्मै काभ्यां केभ्यः। किमपि स्मृतं वा? पश्यन्तु, अत्र नपुंसकलिङ्गे किं के कानि, किं के कानि इति प्रथमा विभक्ति द्वितीया विभक्ति अनयोः रूपाणि सदृशानि, परन्तु केन काभ्यां कैः इत्यतः आरभ्य सप्तमी विभक्तिपर्यन्तं यानि रूपाणि तान्येव रूपाणि पुल्लिङ्गेऽपि सन्ति। केन काभ्यां कैः, कस्मै काभ्यां केभ्यः इति। अर्थात् नपुंसकलिङ्गशब्दस्य प्रथमा विभक्तिः द्वितीया विभक्तिः अनयोः रूपाणि एव पृथक् भवन्ति। ततोऽग्रे अर्थात् तृतीया विभक्तेः चतुर्थ्याः, पञ्चम्याः, षष्ठ्याः, सप्तमी विभक्त्याश्च रूपाणि पुल्लिङ्गवत् भवन्ति। अतः कण्ठपाठकरणे सौलभ्यम्। पदस्य लिङ्गानुसारं प्रश्नवाचकस्यापि लिङ्गं भवति। अर्थात् अत्र मृत्युः, कलहं, पितरं, मृदुता, सर्वदा इति येषु शब्देषु आदौ अस्माभिः अयं शब्दः कस्मिन् लिङ्गे वर्तते, पुल्लिङ्गे वा, स्त्रीलिङ्गे वा, नपुंसकलिङ्गे वा इति सम्यक् अवलोकनीयम्। ततः कस्यां विभक्तौ किं वचनम् इति द्रष्टव्यम्। यदा तस्य शब्दस्य विभक्तिः, लिङ्गं, वचनं च ज्ञायते तदा प्रश्ननिर्माणं बहु सुलभम्। यथा मृत्युः। अत्र मृत्युः इति उकारान्तः स्त्रीलिङ्गशब्दः, प्रथमा विभक्तिः एकवचनं। सुलभं भवति। इदानीं किम् इति शब्दस्य स्त्रीलिङ्गे प्रथमा विभक्तिः एकवचनं का इति। अतः प्रश्नः सिद्ध्यति, का न प्रतीक्षते इति। एवमेव सर्वेषामपि प्रश्नानाम् अर्थात् वाक्यानां प्रश्नरूपेण परिवर्तनं कर्तुं सुलभतया शक्यते। तत्र प्रश्नवाचकशब्देषु कथं, कुत्र, कति, कदा
एतच्चतुष्टयम् अव्ययपदम्। एतानि त्रिषु लिङ्गेषु सप्तसु वचनेषु च न परिवर्तन्ते। अर्थात् अव्ययपदं सर्वदापि एकरूपेण तिष्ठति। यद्यपि सः यस्य स्थाने आगच्छति अथवा अन्यत् किञ्चित् किमपि भवतु, तत् शब्दं सः शब्दः न कदापि स्वस्वरूपं परिवर्तयति। लिङ्गं नास्ति तस्य, अर्थात् सः त्रिषु लिङ्गेषु अपि समानं तिष्ठति। वचनानि न सन्ति, विभक्तयः न सन्ति। अतः अस्माकं विद्वद्भिः उक्तं सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यन्न व्येति तदव्ययम् इति। अत्र पश्यामः, प्रश्ननिर्माणं कृतं। मृत्युः न प्रतीक्षते। पश्यन्तु, कदाचित् अस्माभिः दोषः क्रियते। मृत्युः मया उक्तम् अयं स्त्रीलिङ्गशब्दः इति, परन्तु न, अयं पुल्लिङ्गशब्दः। द्वितीया विभक्तिः एकवचनम् इति। न, मृत्युः इति पुल्लिङ्गशब्दः, प्रथमा विभक्तिः एकवचनं। कः न प्रतीक्षते इति प्रश्नः सिद्ध्यति, न तु का न प्रतीक्षते इति। कलहं कृत्वा नरः दुःखी भवति। अत्र कलहम् इति पुल्लिङ्गशब्दः, द्वितीया विभक्तिः एकवचनं। अत्र कं कृत्वा नरः दुःखी भवति इति प्रश्नः सिद्ध्यति, अथवा किम् इत्यपि। अर्थात् प्रायः कलहशब्दः नपुंसकलिङ्गेऽपि वर्तते। अतः किं के कानि इति द्वितीयाविभक्तेः रूपं समानं भवति। किं कृत्वा नरः दुःखी भवति इत्यपि प्रश्नः भवति। पितरं कर्मणा सेवेत। अत्र पितरम् इति ऋकारान्तपुल्लिङ्गशब्दः, द्वितीया विभक्तिः एकवचनं। किं शब्दस्य द्वितीया विभक्तिः एकवचनं कम् इति। कं कर्मणा सेवेत इति। व्यवहारे मृदुता श्रेयसी। अत्र आकारान्तस्त्रीलिङ्गशब्दः मृदुता इति, प्रथमा विभक्तिः एकवचनं। व्यवहारे का श्रेयसी इति प्रश्नः सिद्ध्यति। सर्वदा, व्यवहारे ऋजुता विधेया। सर्वदा इति कालवाचकशब्दः, अतः अव्ययपदम् आगमिष्यति। अत्र समयसूचकः, कालसूचकः कदा इति। कदा व्यवहारे ऋजुता विधेया। अत्र कलहशब्दः पुल्लिङ्गे नपुंसकलिङ्गे च वर्तते। अग्रे प्रश्नमध्ये त्रीणि क्रियापदानि सन्ति, तानि प्रयुज्य सार्थकवाक्यानि रचयत। अत्र वर्तुलाकारे मध्ये क्रियापदानि दत्तानि त्रीणि, तानि स्वीकृत्य अस्माभिः प्रश्नः कर्तव्यः। यथा मया उच्यते, मनसा मातरं पितरं च किं ब्रूयात् वा। ब्रूयात् नाम वदेत् इति। सेवेत, सेवां कुर्यात्। इदं भवेद्वा अथवा स्यात्, भवेत्। तर्हि मनसा मातरं पितरं च वदेत् इति न शक्यते, स्यात् इत्यपि न शक्यते। अतः किं भवति, सेवेत। अग्रे सत्यं प्रियञ्च ब्रूयात्। यतः सत्यं प्रियं सेवा कर्तुं न शक्यते, भवितुमपि न, अतः सत्यं प्रियं ब्रूयात्। वाचा गुरुं सेवेत। सत्यम् अप्रियञ्च न ब्रूयात्। व्यवहारे कदाचन कौटिल्यं न स्यात्। श्रेष्ठजनं कर्मणा सेवेत।
व्यवहारे सर्वदा औदार्यं स्यात् अनृतं प्रियञ्च न ब्रूयात्। अत्र अग्रे सर्वेषाम् उदाहरणानि दत्तानि तदेव। व्यवहारे सर्वदा औदार्यं स्यात्, अनृतं नाम असत्यं, ब्रूयात् वदेत् वक्तव्यम्, अनृतं प्रियञ्च न ब्रूयात्, मनसा मातरं पितरं सेवेत, सत्यं प्रियञ्च ब्रूयात्, वाचा गुरुं सेवेत, सत्यम् अप्रियञ्च न ब्रूयात्, व्यवहारे कदाचन कौटिल्यं न स्यात्। अस्माभिः दृष्टानि। अग्रे मञ्जूषातः अव्ययपदानि चित्वा रिक्तस्थानानि पूरयत। अत्र मञ्जूषायां 6 पदानि दत्तानि, तानि सर्वाण्यपि अव्ययपदानि। तेषां साहाय्येन अस्माभिः वाक्यस्य रचना कर्तव्या। भक्तः ईश्वरं स्मरति। यदि कश्चन भक्तः तर्हि सः कदाचन ईश्वरं स्मरति वा न, सः सर्वदापि ईश्वरं स्मरति। अतः अत्र सदा इति अस्माभिः लेखनीयं। भक्तः सदा ईश्वरं स्मरति। अत्र उक्तं भक्तः कदा कदा ईश्वरं स्मरति इति। अर्थात् एवमपि अस्माभिः अस्य उत्तरं द्रष्टुं शक्यते। भक्तः प्रातः, मध्याह्ने, सायम् अर्थात् आदिनं किं करोति? ईश्वरं स्मरति। आदिनम् इत्यस्य अन्यत् पदं सदा इति। अतः वाक्यं सिद्ध्यति भक्तः सदा ईश्वरं स्मरति इति। असत्यं वक्तव्यम्। असत्यं किं न वक्तव्यं। न ब्रूयात् सत्यम् अप्रियं। प्रियं सत्यं वदेत्। अत्र प्रियं सत्यं वदेत्, प्रियं तथा सत्यं वदेत्। अर्थात् यः वदति सः प्रियमपि वदेत्, सत्यम् अपि वदेत्। लता मेधा च विद्यालयं गच्छतः। अत्र च नाम समुच्चयार्थकः अव्ययपदं। लता और मेधा इति यथा अस्माभिः व्यवहारः क्रियते तथा और इत्यस्य स्थाने अत्र च इति अस्माभिः प्रयुज्यते संस्कृतभाषायां। कुशली भवान् अपि कुशली भवान्। अपि इति शब्दः संभावना, निंदा, समुच्चयः इत्यादि अर्थेषु प्रयुज्यते। महात्मा गांधी अहिंसां न अत्यजत्। महात्मा गांधी कदाचन अहिंसां न अत्यजत्। कदाचन अर्थात कदापि, कभी भी महात्मा गांधी सर्वदापि अहिंसां न त्यक्तवान् इत्यर्थः। धन्यवादाः।